पाठनाय अस्माकं चत्वारि सोपानानि सन्ति। प्रारम्भिक समये अस्ति श्रवणं, द्वितीय अस्ति भाषणं, तृतीये पठनं, चतुर्थे लेखनं। नाम एतेषां यदि वयं परिपालनं कुर्मः तर्हि भाषाशिक्षणम् ऊर्ध्वगतिं प्रति गच्छति। यदि विपरीतं कुर्मः चेत् अधोगतिः आगच्छति। एतस्मिन् विषये तु वयं जानीमः एव, किन्तु अत्र विषयः एवम् अस्ति यत् श्रवणस्य आवश्यकता किमर्थम् अस्ति, पुनश्च श्रवणकौशलस्य विकासं कथं कुर्मः, एतस्य महत्त्वं किम् अस्ति, पुनश्च भाषणकौशलस्य विकासं वयं कथं कुर्मः, एतस्य महत्त्वं किमर्थम् अस्ति, एतस्मिन् विषये सम्प्रति चर्चां कुर्मः एव। हाँ, कदाचित् यदि प्रश्नः भवति भाषाशिक्षणाय कानि कानि चत्वारि कौशलानि अथवा कौशलानां किञ्चित् सज्जीकरणं स्थापयतु, तर्हि एवं प्रकारेण वयं वक्तुं शक्नुमः श्रवणं, भाषणं, पठनं, लेखनं। पश्यन्तु, श्रवणस्य भाषणस्य आवश्यकता किमर्थं भवति। प्रायतः श्रवणं भाषणम् एककालीनमेव प्रचलति। पश्यन्तु, यत्र कुत्रापि यः कोऽपि भाषणं वदति अथवा ततः पूर्वं सः शृणोति, अर्थात् परिपूरकः एव अस्ति। भाषणात् पूर्वं श्रवणस्य आवश्यकता निश्चितरूपेण भवति। प्रायतः श्रवणं भाषणम् एककालीनम् एव चलति। इदानीं भवन्तः मनसि यदि किमपि चिन्तयन्ति, यदि तदेव मुखेन प्रकाशयितुम् इच्छन्ति, ततः पूर्वं भवन्तः किमपि श्रुतवन्तः। अतः श्रवणं प्रथमं, तदुपरान्त एव भाषणम् आगच्छति। अर्थात् उभयोः समानक्रमेण एव चलन्ति। श्रवणात् पूर्वं परमेव भाषणम् आगच्छति, भाषणात् पूर्वमेव श्रवणम् आगच्छति। यदि कश्चन प्रश्नं पृच्छति तत् श्रवणं भवति कर्णद्वारा, इदानीं भवन्तः मुखेन उत्तरं वदन्ति, तदेव भवति भाषणम्। अतः श्रवणं भाषणम् उभयोः एककालीनम् एव चलन्ति। बालाः प्रारम्भे किमपि श्रुत्वा तदुपरान्त भाषणद्वारा प्रतिक्रियां प्रकाशयन्ति। बालाः कथम् एव स्वस्य प्रतिक्रियां प्रकाशयन्ति इत्युक्ते, प्रारम्भिकसमये किमपि शृण्वन्ति, प्रारम्भिकश्रवणक्रिया तेषां सञ्जातः एव, तदुपरान्त ते किं कुर्वन्ति, भाषणद्वारा स्वप्रतिक्रियां ते प्रकाशयन्ति। यथा वयं कुर्मः तथैव बालाः सन्ति, लघुबालाः प्रारम्भिकसमये ते कर्णद्वारा शृण्वन्ति माता माता इति, तदुपरान्त एव ते वदन्ति मा इति शब्दस्य प्रयोगं कुर्वन्ति। अतः बालानामपि तथैव प्रारम्भिकसमये श्रवणक्रिया भवति, तदुपरान्त एव भाषणक्रियाम् आगच्छति एव। भाषा अर्जने अधिग्रहणे श्रवणस्य भाषणस्य च अधिकमहत्त्वपूर्णा भूमिका वर्तते। भाषा अर्जननिमित्तं श्रवणस्य भाषणस्य अधिकाधिकं महत्त्वम् अस्ति। पूर्वमेव उक्तवान्, भाषा अर्जन समये अपि यदि भाषाम् अर्जनं कथं भवति, श्रवणद्वारा, भाषणद्वारा। तत्र शुद्ध अशुद्धं वयं किमपि न जानीमः, अपशब्दानाम् अपि प्रयोगः अपि तत्र भवति। न जानीमः कः शुद्धशब्दः अस्ति, कः अशुद्धशब्दः अस्ति। अतः भाषा अर्जने इत्युक्ते भाषाणां केवलं ज्ञानविषये यदा आगच्छति, लघुबालाः नाम बहूनां शब्दानां ज्ञानप्राप्तिं कुर्वन्ति, तस्य कारणं किं भवति, तस्य कारणं भवति भाषा अर्जनमेव। भाषा अर्जनसमये कस्य आवश्यकता नास्ति, ज्ञानस्य आवश्यकता न भवति। अतः तत्र भाषणस्य पुनश्च श्रवणस्य अत्यधिक आवश्यकता अस्ति। लघुबालाः ये केऽपि शब्दानां ज्ञानं भवति, माता पिता भ्राता गृह धेनु, एतेषां शब्दानां ते केवलं शृण्वन्ति, अनन्तरमेव प्रकाशनं कुर्वन्ति भाषणद्वारा। सामान्य मातृभाषा वदामि, मातृभाषायाः आवश्यकता अस्ति अथवा नास्ति, कृपया एकवारं भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु, येन तस्य आवश्यकतां वयम् अग्रे न स्थापयामः। प्रायतः आमे कौन देखिथाउ ना, समाज रे भाषण एवं श्रवण, शुणिबा एवं कहिबा उभय काम गोटे थरे चली थाए। पिला माने प्रारंभिक समय कौन करिथांती, शुणी थांती, किछि मध्ये शुणंती, परवर्ती तदुपरांत अर्थात परवर्ती समय से कौन करती, भाषण द्वारा निज प्रतिक्रिया को प्रकाश करिथांती। जबकि किस समय पूर्व ही मुझे गोटे ये पॉइंट गोटे आपड़ी आपको ओडिया आवश्यकता ना, तो आपने से शब्दटी को शुणी परवर्ती समय कमेंट आपने जनइबे जे आपन को ओडिया ट्रांसलेशन करी कहबाटा दरकार ना नाही, बुझेबार आवश्यकता अच्छी ना नाही। तो सेपरी भाव में पिला माने मध्य करिथांती, सेमानकु जेतेबेले मध्य कि प्रश्न करती प्रारंभिक समय से शुणती एवं ताहापर ताहाको प्रकाश करिथांती। भाषा अर्जन रे बा अधिग्रहण रे कौन श्रवण एवं भाषणर अधिक महत्वपूर्ण भूमिका रही। भाषा अर्जन अर्थात भाषा को केवल जानिबा पई, किसी शब्द को आमको जानिबा कौन दरकार ना, श्रवण भाषण आवश्यकता निहाती रूप रही। छोट पिला मानक देखिथिबा, से जेते शब्द हो, बापा माँ भाई भौणी घर गाई बिलेई कुकुर एते सबू शब्द से जानती, तो एगुड़ी कौन करती से प्रारंभिक समय शुणती, परवर्ती समय से गुड़ी से प्रयोग करी जपरिक आम मैंने पिला बेले संस्कृत
यही जो अवर्गीय ज को बारंबार प्रयोग करती कारण कौन रही जदिपि यही जटी आम संस्कृत में ना तथापि यार प्रयोग आम संस्कृत में कर दियंती कारण रही यार ना पिला बेले आम जिनटी शुणी देइछंती। तो भाषा अर्जन बा श्रवण भाषा अर्जन में श्रवण एवं भाषण भूमिका अधिक महत्वपूर्ण अटे। तो वर्तमान देखिबा भाषा विकास रे श्रवणर भूमिका कौन रही भाषा शिक्षणे श्रवण कौशल से महत्वपूर्ण भूमिका अस्ति। शिशु मातृगर्भात् एव शृणोति यथा अभिमन्युग्रह आद्यः। भाषा शिक्षणस्य प्रारम्भिकं कौशलमेव भवति श्रवणं। पुनश्च शिशुः कुतः शृणोति इत्युक्ते मातृगर्भात् एव शृणोति। तदर्थं सः नाम यदा मातृगर्भात् जन्म नयति यदा तस्य स्मरणशक्तिः आगच्छति तदा शृणोति इति नास्ति एव, मातृगर्भात् एव सः शृणोति। अचेतन अवस्थायां सः नाम सर्वं वृत्तान्तं शृणोति यथा अभिमन्यु। अभिमन्यु विषये तो वयं जानीमः एव, अभिमन्यु मातृगर्भे स्थित्वा एव चक्रव्यूह रचना विषये एव ज्ञानं प्राप्तवान् एव। यस्मात् कारणात् अग्रिमदिवसे सः महाभारतयुद्धे चक्रव्यूह मध्ये प्रवेशं कृतवान्। अतः मातृगर्भात् एव बालानां श्रवणप्रक्रियां प्रारम्भं भवति। प्रह्लाद अपि तथैव मातृगर्भे यदा आसीत् तदा एव विष्णु महात्म्यं श्रुतवान्। परवर्तिकाले विष्णुदेवस्य एव सर्वदा स्तुतिं कृतवान्। अतः वक्तुं पारयामः मातृगर्भात् एव बालानां श्रवणशक्तेः वृद्धिः भवति। अतः बहवः वृद्धजनाः वयोज्येष्ठजनाः वदन्तः सन्ति अपि यदा कदापि यदि कश्चन गर्भवती अस्ति तस्मिन् काले अस्माकं किं करणीयं सर्वदा उत्तमवाक्यानां प्रयोगं करणीयं, समीचीनवाक्यानां प्रयोगं करणीयं, येन तेषां तासां गर्भे यः शिशुः अस्ति तस्य समुचितविकासः भवति। अतः गर्भवती महिलानां कृते वदन्ति रामायणं पठतु, भगवद्गीतां पठतु, उपनिषदानि पठन्तु, उपनिषदानां पठनं करोतु। अतः मातृगर्भात् एव शिशूनां कृते यदि वयं सम्यक् ध्यानं दद्मः, सम्यक् ज्ञानं प्रदानं कुर्मः, तेन शिशूनां विकासः निश्चयेन भवति। अष्टवक्रः अपि तथैव मातृगर्भात् एव ज्ञानं प्राप्तवान् एव। परवर्ती बिन्दुं प्रति गच्छामः। शिशु प्रारम्भिककाले एव मातुः कण्ठात् शब्दान् श्रुत्वा सन्नै सन्नै वक्तुं प्रयासरतः भवति। संशयः नास्ति, अस्माकं प्रथमः गुरु एव भवति माता। मातृगर्भात् यदा वयम् अवतरामः तस्मिन् समये वयं किं शृणुमः, एकमेकं शब्दं शृणुमः। मातुः कण्ठात् एकमेकं शब्दं श्रुत्वा एव तस्य वारं वारं प्रयोगं कृत्वा अस्माकं शब्दज्ञानस्य वृद्धिः भवति। यथा लघुबालाः प्रारम्भिकसमये माता इति वदन्ति, पिता इति वदन्ति, भ्राता इति वदन्ति, मातुलः इति वदन्ति। तेषां ज्ञानं कुतः सः प्राप्नोति इत्युक्ते यदा सः लघु भवति, यदा सः अचेतन अवस्थायाम् एव भवति तस्मिन् काले मातुः कण्ठात् एतत् सर्वं श्रुत्वा एव सः तस्य ज्ञानम् एव प्राप्नोति। अतः वक्तुं शक्नुमः भाषा विकासे श्रवणस्य भूमिका यथा महत्त्वपूर्णा अस्ति, श्रवणस्य विकासे मातुः स्थानं तथैव अस्ति एव। मातुः विना बालानां श्रवणकौशलस्य विकासं कदापि न भवति। सामान्य मातृभाषा एव एतत् सर्वं वृत्तान्तं लघुरूपेण सूचयामि। भाषा शिक्षण कौन श्रवणकौशल भूमिका महत्वपूर्ण रही। पिलाटी माँ गर्भरु ही भाषा शिक्षा को आरंभ करें, जपरी कहीपर अभिमन्यु, प्रह्लाद, अष्टवक्र एम उदाहरण नहीं पार। एवं शिशु प्रारंभिक समय माँ कंठर शब्दगुड़ी शुणी बारंबार से गुड़ी से अभ्यास करी निजर ज्ञान को से बुद्धि करें। परवर्ती समय श्रवण कौशल से विकासाय केचन उपायाः सन्ति। यथा बालानां एक शिक्षक, भाषा शिक्षक रूपेण अथवा संस्कृत भाषा शिक्षक रूपेण बालानां संस्कृत श्रवणकौशलस्य विकासं कर्तुं वयं किं कर्तुं पारयामः। यथा मातृभाषां तु माता वदति चेत् ते श्रोतुं पारयन्ति, किन्तु इदानीं पश्यन्तु संस्कृतक्षेत्रे तस्य श्रवणकौशलस्य कथं विकासं कुर्मः। अतः तत्र संस्कृतशिक्षकस्य भूमिका महत्त्वपूर्णं भवति। शिक्षकः किं करोति, बालकथाः, शिशुगीतानि, अभिनयगीतानि कर्तुम् अर्हति। छात्राः तु न जानन्ति, यथा मातृभाषा उपलब्धा अस्ति, हिंदी भाषा अस्ति, आङ्ग्लभाषा अस्ति, अतः परिवारे वार्तालापं कुर्वन्ति चेत् बालस्य एव विकासं भवति। किन्तु संस्कृतस्य तथा परिवेशः नास्ति। संस्कृतस्य कुत्रापि व्यवस्था नास्ति यत् सः संस्कृतभाषणं श्रोष्यति। अतः अत्र शिक्षकस्य भूमिका महत्त्वपूर्णा भवति। लघुबालाः सन्ति, तेषां कृते बालकथा वक्तव्यं। पुनश्च शिशुगीतानि, अभिनयगीतानि, चटकगीतं भवितुम् अर्हति, एकः शृगालगीतं भवितुम् अर्हति।
अनेन तेषां श्रवणकौशलस्य विकासः भवति। यदि केवलं गीतम् आवृत्ति इति नास्ति, अभिनयद्वारा यदि एकं वारं गीतमपि भवति चेत् इतोपि उत्तमं भवति। अतः श्रवणकौशलस्य विकासार्थं बालकथाः, शिशुगीतानि, अभिनयगीतानि कर्तुं सः अर्हति। इतोपि कक्षासु सुभाषितानि, प्रहेलिकाः अपि वक्तुम् अर्हति, येन तेषां श्रवणकौशलस्य विकासं भविष्यति। पुनश्च बालानां कृते श्रवणकौशलस्य विकासाय उत्तमपरिवेशः स्यात्। एवमपि भवति, बालाः भिन्नपरिवेशे जन्मग्रहणं कुर्वन्ति, अतः ते तथैव अपशब्दाः एव प्रयोगं कुर्वन्ति। यथा पश्यामः, बस्तिस्थानेषु ये जनाः भवन्ति तेषां भाषा ज्ञानं तथा न भवति, बहुवारम् अपशब्दानाम् एव प्रयोगं कुर्वन्ति। तस्य कारणं किम् अस्ति? उत्तमपरिवेशस्य अभावः भवति। अतः उत्तमपरिवेशः प्रारम्भिकसमये बालानां कृते दातव्यं। परिवारे अपि सर्वे साधु स्यात्। परिवारे अपि यदि परिवारे शिशु जन्म नेति किन्तु परिवारे सर्वदा कोलाहलः भवति, अनेनापि किं भवति, बालस्य श्रवणकौशलस्य विकासं तथा न भवति। अतः अस्माकम् एतेषु विषयेषु अपि ध्यानं दातव्यम्। श्रवणकौशलर विकास में आम मैंने कौन कौन करने को ये कहुई ना, सामान्य रूप से जब कह पिला आम जेहेतु गोटे संस्कृत शिक्षक हिसाब से, कहीं अन्य शिक्षक अन्य भाषा शिक्षक मानी से आवश्यक पड़ न था। मातृभाषा हिंदी इंग्लीश कहीं एगुड़िकर व्यवहार घरे होता है, दैनंदिन जीवन में होता है, किंतु संस्कृतर व्यवहार जेहेतु दैनंदिन जीवन में ना, जड़े संस्कृत भाषा शिक्षक हिसाब से संस्कृत शिक्षकर दायित्व द्विगुणित हो जाऊँगी। एणु से कौन करने पड़ी था ना, बाल कथा अर्थात छोट छोट पिला जो गप गुड़िक आवश्यक सेपरी गप गुड़िक कहवाक पड़ी था। शिशु गीत छोट छोट पिला जो सब गीत गुड़िक आवश्यक रही, जेपरिक संस्कृत में कहीपर चटक चटक ये किसी गीत रही से गुड़ी प्रयोग कर। एक श्रृगाल गीत को आम अभिनय मध्यम पढ़ाई पार। मम माता देवता गीत को पिला निकट आवृत्ति कर, जहाद्वारा से श्रवण कौशल विकास हो पार। सुभाषित प्रहेलिका इत्यादि पिला कह, जहाद्वारा से शब्द ज्ञान बढ़। से भली पिला एक उत्तम परिवेश देवा दरकार, जो कि पिला माने किसी ज्येष्ठ पिला माने कि संस्कृत में कथबार्ता होउथिबे, जो अपशब्दर प्रयोग अधिक होउनथुबा, ताहा द्वारा मते तार श्रवण कौशल विकास हो पार। हाँ, आहरी आम कर पिला आम किसी भिडियो देखई पार, जो कि दूरदर्शन रे आमर जो न्यूज आसी सकाल समय से भली संस्कृत न्यूज को आम से निकट में उपस्थापन करें। जब यह सब करें श्रवण कौशल पिला विकास हो पार। श्रवण कौशल विकास द्वारा कौन क्यों क्यों क्षेत्र लाभ होता है? श्रवण कौशल से विकास है न कुत्र कुत्र छात्राणां लाभः भवति इत्युक्ते ते शुद्ध उच्चारणं जानन्ति। यदि श्रवण कौशल से विकास सम्यक्तया भवति, छात्राः शुद्ध उच्चारणं कर्तुं पारयन्ति। द्वितीय, शब्दभण्डारस्य बुद्धिः भवति। से यावत् शृणोति तावत् तस्य शब्दभण्डारस्य बुद्धिः भवति। बाल्यकाले यः यावत् श्रुतवान् तस्य शब्दभण्डारं तावदेव वृद्धिः भवति। पुनश्च महत्वपूर्ण तत्वानां ग्रहणं करोति। कुत्रचित् चर्चा चलति, तत्र स उपविश्य सम्यक् रूपेण शृणोति। अतः तत्र ये महत्वपूर्ण अंशाः सन्ति तान् अपि सः स्वीकरोति। अन्येषाम् अभिवृत्तीनां ग्रहणं करोति। सम्यक् रूपेण यदि वयं श्रवणं कुर्मः, कः किं वदति, कस्य आशयः किम् अस्ति, एतत् सर्वमपि वयं ज्ञातुं पारयामः। अतः श्रवणकौशलस्य भूमिका अत्रापि महत्वपूर्णं भवति एव। पुनश्च ध्वनीनां विभेदीकरणं, यदि कश्चन किमपि कष्टवाक्यं क्लिष्टवाक्यम् उक्तवान्, तस्य विभेदीकरणं ध्वनीनाम् अर्थात् वाक्यस्य विभेदीकरणम् अपि कर्तुम् अर्हति। अतः वक्तुं शक्नुमः एव श्रवणकौशलस्य विकासे एतेषां भूमिका महत्वपूर्णं भवति। यदि छात्रस्य श्रवणकौशलस्य विकासं कुर्मः तर्हि छात्राणाम् एतादृशक्षेत्रेषु लाभः भवति। सः शुद्ध उच्चारणं कर्तुम् अग्रे पारयति। यथा बाल्यकाले अस्माकं स-त्रयं तालव्य स मूर्धन्य स दन्त्य स त्रयाणाम् उच्चारणं समानरूपेण बाल्यकाले अस्माकम् अभवत्। अतः इदानीं कस्य प्रयोगः कुत्र भवति वयं ज्ञातुं न पारयामः। यदि सम्यक् रूपेण शृणुमः चेत् शब्दभण्डारस्य वृद्धिः भवति। यः यावत् शृणोति सः तावत् वक्तुम् अर्हति, तावत् लेखितुं पारयति, तावत् पठितुम् अर्हति। अतः शब्दभण्डारस्य अपि वृद्धिः अपि भवति। महत्वपूर्ण ये तत्वानि सन्ति तेषामपि यदि सम्यक् रूपेण शृणोति चेत् ग्रहणमपि कर्तुं पारयति। केवलं यथा हंसः केवलं जलतः क्षीरं यथा पिबति तथैव तेषामपि भवति। अन्येषाम् अभिवृत्तीनां ग्रहणं भवति। यः कः किं वदति तस्य अभिवृत्तिमपि सः प्राप्तुम् अर्हति। ध्वनीनाम् अपि विभेदीकरणं कर्तुं सः पारयति। सामान्य ओडिया भाषा वर्तमान कही दूची
ପିଲାଙ୍କର ଶ୍ରବଣ କୌଶଳ ବିକାଶ ହେବା ଦ୍ୱାରା ପିଲାମାନେ ଶୁଦ୍ଧ ଉଚ୍ଚାରଣ କରିବା ପାଇଁ ସକ୍ଷମ ହୋଇଥାନ୍ତି। ଯଦି ପିଲାମାନେ ପ୍ରତ୍ୟେକ ବର୍ଣ୍ଣକୁ ପ୍ରତ୍ୟେକ ଶବ୍ଦକୁ ସଠିକ ରୂପରେ ଶୁଣିଛନ୍ତି ଭବିଷ୍ୟତରେ ମଧ୍ୟ ସେମାନେ ସେହି ଶବ୍ଦ ଗୁଡ଼ିକୁ ଶୁଦ୍ଧ ଉଚ୍ଚାରଣ କରିବା ପାଇଁ ସକ୍ଷମ ହୋଇଥାନ୍ତି। ଶବ୍ଦ ଭଣ୍ଡାର ବୃଦ୍ଧି ହୋଇଥାଏ। ପିଲାଙ୍କର ଯେତେ ସବୁ ଶବ୍ଦ ଭଣ୍ଡାର ଅଛି ଯେତେ ସେମାନେ ଶୁଣିବେ ସେମାନଙ୍କ ସେତେ ଶବ୍ଦ ଭଣ୍ଡାର ବୃଦ୍ଧି ହୋଇଥାଏ। ଏଣୁ ଶବ୍ଦ ଭଣ୍ଡାର ବୃଦ୍ଧି ପାଇଁ ମଧ୍ୟ ଶ୍ରବଣ କୌଶଳର ବିକାଶ ନିହାତି ରୂପରେ ଆବଶ୍ୟକ। ମହତ୍ତ୍ୱପୂର୍ଣ୍ଣ ତତ୍ତ୍ୱଗୁଡ଼ିକୁ ଗ୍ରହଣ କରିବା ପାଇଁ ମଧ୍ୟ ଶ୍ରବଣ କୌଶଳର ବିକାଶ ନିହାତି ରୂପରେ କରିବା ଦରକାର। ପିଲାର ଯଦି ଶୁଣିବାରେ ଯଦି ଇଚ୍ଛା ନାହିଁ ବା ଠିକ୍ ରୂପରେ ଯଦି ସେ ଶୁଣିପାରୁନି ଶିକ୍ଷକ କ୍ଲାସ୍ରେ ପଢ଼ାଇବା ସମୟରେ ଯେଉଁ ଇମ୍ପୋର୍ଟାଣ୍ଟ କୋଶ୍ଚିନ୍ ଗୁଡ଼ିକ କହିବେ ଯେଉଁ ମୁଖ୍ୟ ମୁଖ୍ୟ ବିଷୟ କହିବେ ସେଗୁଡ଼ିକରେ ମଧ୍ୟ ତାହାର ମନ ଲାଗିନଥାଏ। ଏଣୁ ମହତ୍ତ୍ୱପୂର୍ଣ୍ଣ ତତ୍ତ୍ୱଗୁଡ଼ିକୁ ଗ୍ରହଣ କରିବାରେ ମଧ୍ୟ ଶ୍ରବଣ କୌଶଳର ଆବଶ୍ୟକତା ରହିଛି। ଅନ୍ୟେଷାଂ ଅଭିବୃତ୍ତୀନାଂ ଗ୍ରହଣମ୍ ଅନ୍ୟମାନଙ୍କର ଯେଉଁ ଅଭିବୃତ୍ତି ଅର୍ଥାତ୍ ଯେଉଁ ଚିନ୍ତନ କଥନ ରହିଛି ତାହାକୁ ମଧ୍ୟ ଗ୍ରହଣ କରିବା ପାଇଁ ଯଦି ଆମର ଶ୍ରବଣ କୌଶଳ ଠିକ୍ ଅଛି, ଯଦି ଆମେ ଠିକ୍ ରୂପରେ କୌଣସି ବିଷୟକୁ ଶୁଣୁଛନ୍ତି, କୌଣସି ବ୍ୟକ୍ତି ରାଗିକି ମଧ୍ୟ ଯଦି ଗୋଟେ କଥା କହୁଛି ସେ ବିଷୟଟିକୁ ମଧ୍ୟ ଆମେ ଠିକ୍ ରୂପରେ ଗ୍ରହଣ କରିପାରିବା। ଧ୍ୱନିନାଂ ବିଭେଦୀକରଣ ଧ୍ୱନି ଅର୍ଥାତ୍ ଯଦି କେହି କୌଣସି ବ୍ୟକ୍ତି ଯଦି କିଛି କହିଲେ ତ ସେଗୁଡ଼ିକୁ ମଧ୍ୟ ବିଭେଦୀକରଣ ପାର୍ଟ ପାର୍ଟ କରିକି ମଧ୍ୟ ଆମେ କିଛି କହିବା ପାଇଁ ମଧ୍ୟ ସକ୍ଷମ ହୋଇଥାଉ। ତ କହିପାରିବା ଭାଷା ଶିକ୍ଷଣରେ ଗୋଟେ ଭାଷା ଶିକ୍ଷକ ରୂପରେ ପିଲାଙ୍କର ଶ୍ରବଣ କୌଶଳର ବିକାଶ କରିବା ନିହାତି ରୂପରେ ଦରକାର। परवर्ती बिंदुं पश्यामः भाषणम् अथवा कथनकौशलस्य विकासः। बालानां भाषणम् अथवा कथनकौशलस्य विकासस्य आवश्यकता कथमस्ति वा किमर्थमस्ति, कः लाभः अस्ति, तेन छात्राणां कः लाभः भवति, शिक्षकस्य तत्र दायित्वं किम् अस्ति, मूल्याङ्कनं पुनः कथं शिक्षकः करिष्यति। अतः एतेषु सर्वेषु विषये चर्चां कुर्मः एव। भाषाशिक्षणे द्वितीयं कौशलं भवति एव अस्माकं भाषणम् अथवा कथनकौशलं जानीमः एव। चत्वारि कौशलानि सन्ति। तत्र प्रारम्भिकसमये अस्ति श्रवणं, भाषणं, पठनं, लेखनम्। अतः तत्र द्वितीयकौशलम् अस्माकं भवति भाषणकौशलं। स्वभावं चिन्तनं मौखिकतया अभिव्यक्तिकरणम् एव भाषणम् इति उच्यते। अर्थात् अहं मनसि यत् चिन्तयामि तदेव भवतां पुरतः एव उपस्थापयामि, तदेव भाषणं भवति। यद् भवन्तः मम ध्वनिं शृण्वन्ति तदेव भाषणम् इति वक्तुम् अर्हन्ति। सभासु नेतारः यद् वदन्ति तेषां मनसि यद् अस्ति तदेव ते वदन्ति, कदाचित् मिथ्या अपि वदन्ति एव। अतः तेषां मनसि यद् अस्ति तदेव मौखिकतया वक्तव्यं, लिखितरूपेण नास्ति। लिखितरूपेण लेखनं भवति, मौखिकरूपेण वक्तव्यम्, अभिव्यक्ति इत्युक्ते वक्तव्यम् एव भाषणम् इति उच्यते एव। यदा वयं कस्यचित् पुरतः स्वभावम् अभिव्यक्तिं कुर्मः तदेव भाषणम् इति उच्यते। यदि कस्यचित् पुरतः यदा कदापि वयं किं कुर्मः, भाषणं दद्मः, तत्र अस्माकं किम् अस्ति, स्वभावं वयं तत्र प्रकटयामः चेत् तत्र किम् अस्ति, भाषणम् इति उच्यते। यथा इदानीं भवतां पुरतः अहम् अत्र वदामि, अतः एतत् किम् अस्ति एव भाषणम् इति वक्तुं शक्नुमः। तथैव लघुबालाः यत् किमपि यत्र कुत्रापि येषां पुरतः अपि वदन्ति ते तेषां मनोभावं यथा यत्र कुत्रापि अपि प्रकाशयन्ति तदेव भवति भाषणमेव। सामान्य मातृभाषाରେ କିଛି କହିଦେଉଛି, ଆମର ଭାଷଣ କୌଶଳର ବିକାଶ ନିମନ୍ତେ ବା ବିକାଶର କାହିଁକି ଆବଶ୍ୟକତା ରହିଛି। ଭାଷା ଶିକ୍ଷଣର ଦ୍ୱିତୀୟ କୌଶଳ ଅଟେ ଆମର କ'ଣ ନା ଭାଷଣ ବା ଶ୍ରବଣ କଥନ କୌଶଳ। ନିଜର ଭାବ ବା ଚିନ୍ତନକୁ ମୌଖିକ ରୂପରେ ଅଭିବ୍ୟକ୍ତି କରିବାକୁ କୁହାଯାଇଥାଏ ଭାଷଣ କୌଶଳ। निज मनरे जो चिंतन अच्छी जो आम मौखिक रूप से अभिव्यक्ति करें ताहा आमर भाषण। भगवान निकट में आम जो प्रार्थना करें कथन बा भाषण कौशल विकास बोलिकी। तो भाषण कौशल आवश्यकता बहुत रही पिला जीवन में, कहीं जो मैंने जिते भल भाषण दे था से जीवन में सेते भल परिमाण परिवर्तन आसी थाए। ओडिया रे गोटे ढग रही कौन रही, कही जानिले कथा सुंदर, अर्थात जी भल कही पारे खराब कथा हेले मध्य ता भल लगी थाए। तो कहबा गले यही रही जो मैंने भल कही पारती से पचा चिंगुड़ी बिकी पारती। एणु कथन कौशल विकास छात्र मान निकट निहाती रूप आवश्यक रही। श्रुत्व प्राप्य ज्ञान से मूल्यांकनम कथम कुर्मः एतस्मिन् विषये सामान्य रूपेण एव पश्यामः। भाषण कौशलस्य लाभः कः अस्ति तदेव एकवारं पश्यन्तु। श्रुत्व ज्ञान से मूल्यांकनार्थम एवं अस्माकं श्रवण भाषण कौशलस्य ज्ञानम् आवश्यकम् अस्ति। अर्थात अहं किमपि उक्तवान् इदानीं मौखिक रूपेण तदेव पृच्छामि, तदेव भाषण कौशलस्य मूल्यांकनं भवति। यद् भवन्तः श्रुतवन्तः तस्य एव मूल्यांकनं भवति। पुनश्च शिशूनां जिजगूढं दूरीकरणं,
कदाचित् छात्राः भयम् अनुभवन्ति सभासु मण्डपेषु ते तथा वक्तुं न समर्थं भवन्ति कथनकाले कदाचित् भयम् अनुभवन्ति अतः शिशूनां यद् जिजगुण अस्ति तदेव दूरीकरणम् एव अस्माकम् अन्यमेकं लक्ष्यं भवति भावविचार तथा ज्ञानस्य अभिव्यक्तिकरणम् अस्माकं मनसि यदस्ति यत् चिन्तनमस्ति यद् भावमस्ति तस्य अभिव्यक्तिकरणम् अपि अभिव्यक्ति इत्युक्ते प्रकाशनमेव प्रकाशनम् अपि भाषणकौशलस्य एकः अंशः अस्ति अतः छात्राणां कथम् अस्मिन् क्षेत्रे विकासः भविष्यति तदर्थमपि अस्माकं चिन्तनीयं प्रवहमानभाषणे कुशलता प्राप्ति प्रवहमान इत्युक्ते यत् गतिः अस्ति अस्माकं भाषाक्षेत्रे यत् प्रवहमान आवश्यकम् अस्ति तस्मिन् क्षेत्रे अपि कुशलता प्राप्तिनिमित्तम् अपि आवश्यकता भवति विद्यालयकार्यक्रमेषु सक्रियतया भागग्रहणार्थम् अपि भाषणकौशलस्य विकासस्य नित्यन्तम् आवश्यकं भवति कश्चन सम्यक् रूपेण भाषणं दातुं न अर्हति यदि तस्य भाषणकौशलार्थं यदि प्रयासं कुर्मः अग्रिमदिवसे सः साहित्यिककार्यक्रमेषु भागं ग्रहीतुम् अर्हति अतः छात्राणां भाषणकौशलस्य विकासस्य नित्यन्तम् आवश्यकं भवति सामान्य मातृभाषाରେ କହିଦେଉଛି ଶୁଣିକି ପିଲାଟି ଯେଉଁ ବିଷୟଟିକୁ ଶୁଣିଲା ତାହାର ମୂଲ୍ୟାଙ୍କନ ନିମନ୍ତେ ଭାଷଣ କୌଶଳ ନିତ୍ୟାନ୍ତ ଆବଶ୍ୟକ ହୋଇଥାଏ ଦ୍ୱିତୀୟରେ ପିଲାଙ୍କର ଯେଉଁ ଝିଝକପଣ ରହିଥାଏ ପିଲାମାନେ କହିବା ସମୟରେ ଯେଉଁ ପାଟି ଥରିଥାଏ ସେଇ ଗୁଣଟିକୁ ଦୂର କରିବା ପାଇଁ ଭାଷଣ କୌଶଳ ବା କଥନ କୌଶଳର ଆବଶ୍ୟକତା ରହିଛି ଭାବ ବିଚାର ତଥା ଜ୍ଞାନର ଅଭିବ୍ୟକ୍ତି ନିମିତ୍ତ ମଧ୍ୟ ପିଲାଟି କ'ଣ ଚିନ୍ତା କରୁଛି ପିଲାଟିର କେତେ ଦୂର ଜ୍ଞାନ ରହିଛି ଏହି ବିଷୟକୁ ଜାଣିବା ପାଇଁ ମଧ୍ୟ ଭାଷଣ କୌଶଳର ଆବଶ୍ୟକତା ରହିଛି ଯେପରିକି କ୍ଲାସ୍ରେ ଦେଖୁଥିବା ବହୁତ ଗୁଡ଼ିଏ ପିଲା ବସିଥାନ୍ତି କିଛି ପିଲା ସେଠି ବହୁତ ରୂପରେ ଭଲ ଠିକ୍ ରୂପରେ ଅନେଇଥାନ୍ତି କିନ୍ତୁ ସେମାନେ ପାଠ ଶୁଣି ନଥାନ୍ତି ତ ପିଲାଟି କେତେ ଦୂର ପାଠ ଶୁଣିଛି ତାହାର ମୂଲ୍ୟାଙ୍କନ ପାଇଁ ଭାଷଣ କୌଶଳର ଆବଶ୍ୟକତା ରହିଛି ପ୍ରବାହମାନ ଭାଷଣେ କୁଶଳତା ପ୍ରାପ୍ତି କଣ୍ଟିନ୍ୟୁଅସଲି ପିଲାଟି କେତେ ଦୂର କହିପାରୁଛି ତାହା ଜାଣିବା ପାଇଁ ମଧ୍ୟ ଆମକୁ କ'ଣ ଦରକାର ଭାଷଣ କୌଶଳର ମଧ୍ୟ ବିକାଶ କରିବା ଦରକାର ପିଲାଙ୍କର ବିଦ୍ୟାଳୟ କାର୍ଯ୍ୟକ୍ରମେଷୁ ସକ୍ରିୟତୟା ଭାଗ ଗ୍ରହଣ विद्यालय कार्यक्रम सक्रियता रूप से भाग ग्रहण करने जपरी कर भाषण कौशल विकास करने नित्यंत आवश्यक रही परवर्ती भाषण कौशल विकास कौन कौन उपाय रही विषय को आम देखा पिलांकर किपरि भाषण कौशल मूल्यांकन करवा देखा कथन अथवा भाषण कौशल से विकास है केचन उपाय आसन्ति एकम कथम उक्त स्व भाषया वक्तुं वयं वदामः प्रारंभिक समय शिक्षक किं करोति छात्राणां भाषण कौशलस्य अथवा भाषण कौशलस्य मूल्यांकनार्थम् एकं कथां वदति श्रवणकौशलम् अभवत् इदानीं भवन्तः यत् किमपि श्रुतवन्तः इदानीं स्वमातृभाषया वदन्तु तत्र व्याकरणगत अशुद्धतां तेन शिक्षकः न पश्यति केवलं वक्तुमेव वदति अनेन छात्राणां किं भवति भाषणकौशलस्य अथवा कथनकौशलस्य विकासः भवति अतः तदर्थं शिक्षकः किं कर्तुम् अर्हति पंचतंत्रादि बालकथादि उक्त्वा तस्य सारं वक्तुं वदामः एकं कथां वदामः सिंहशशक कथा छात्राणां कृते उक्तवन्तः इदानीं तस्य सारं भवन्तः स्वमातृभाषायां वदतु अनेन छात्राणां किं भवति ज्ञानस्य मूल्यांकनं भवति ते कियत् ज्ञातवन्तः तद् वयं ज्ञातुं पारयामः पुनश्च तेषां भाषणकौशलस्य अपि विकासः भवति घटनादिविषये वर्णनं कर्तुं वदामः यथा गणतंत्र दिवस भवति विद्यालय गणतंत्र दिवस कथम अभवत् एकवारं तस्मिन् विषये पंचवाक्यानि वदन्तु अथवा भवतः परिवारे के सन्ति विषयेऽस्मिन् 10 वाक्यानि वदन्तु अनेन अपि छात्राणां किं भवति भाषणकौशलस्य विकासः भवति तदुपरि इतोपि वयं कर्तुं पारयामः गीतानाम् आवृत्तिः अपि कर्तुं पारयामः गीते इत्युक्ते भगवद्गीता अत्र चिन्तयितुम् अर्हामः संस्कृतगीतानां विषये अपि चिन्तयितुम् अर्हामः एव छात्राणां भाषणकौशलस्य विकासार्थं संस्कृतसङ्गीतानि गीतानि अपि वयं कर्तुं पारयामः तेषां कृते अपि वयम् अवसरं दद्मः येन तेषां भाषणकौशलस्य विकासः भवति यतोहि कक्षामध्ये सर्वे छात्राः समानाः न भवन्ति एव केचन सङ्गीतेषु प्रियाः भवन्ति केचन नृत्येषु प्रियाः भवन्ति केचन भाषणे प्रियाः भवन्ति अतः भाषणकौशलस्य विकासाय वयं वक्तुं पारयामः यत् भवन्तः संगीतानाम् अभ्यासं कुर्वन्तु तदा आगत्य आवृत्तिं कुर्वन्तु अग्रे अस्ति साहित्यिककार्यक्रमेषु भागग्रहणाय प्रेरयामः यथा अस्माकं यत्र साहित्यिककार्यक्रमाः भवन्ति कुत्रचित् सङ्गोष्ठी भवति कुत्रचित् आशुभाषणस्पर्धा भवति पुनश्च वाग्वर्धिनी भवति अत्रापि वयं भागं ग्रहीतुमपि सूचयामः अनेनापि छात्राणां भाषणकौशलस्य विकासः भवति एव
पुणी थे सामान्य रूप से कौच पिलांकर भाषण कौशल विकास करने पिला आम गोटे गप कह गपर सारांश कहवाई आम पिला कहीपर जहाद्वारा आम जापर पिलांकर भाषण कौशल बा पिलांकर कहवा शैली केते दूर ठीक अच्छी से भाषा ज्ञान केते दूर ठीक अच्छी। परवर्ती विषय रही पंचतंत्र अथवा किसी छोट छोट पिला निमंते गप रही से गप गुड़ कहवा एवं कहीदे प्रथमे कहवा पर तार सार कथन कहवाई कहवा जहाद्वारा जापर पिलाटीर श्रवण केते दूर होती एवं पिलाटीर ज्ञान केते दूर रही। परवर्ती विषय रही घटना आदि विषय वर्णन करिया कहवा जेकोसी गोटे घटना कहीदे तार वृत्तटी को कहवाई कहवा जेपरिक छोटिया पिला देखिए पसंद करती कार्टून देखिए पसंद करती छोटा भीम विषय कहीदे छोटा भीम विषय काली तुम मैंने कौन देख कह तो से पिला कहीपर जेहेतु क्लास रे सब पिला सामान न था एणु आम पिला गीत सुभाषित एगुड़ी को अभ्यास कराइबा एगुड़ी को अभ्यास कर एगुड़ी को आवृत्ति करने पिला कहीपर प्रेरणा दे पारिबा। साहित्यिक कार्यक्रम गुड़ी को आम मैंने आयोजन करिपरिबा जहाद्वारा पिला माने सक्रियता सेठारे देखै परिबे। साहित्यिक कार्यक्रम गुड़िकर माने कहवा भाग ग्रहण करने जहाद्वारा पिलांकर भाषा विकास हो पारिबो। साहित्यिक कार्यक्रम इत्युक्ते यथा संगोष्ठी वाग्वर्धिनी यू आयोजन करने कहीपर जहाद्वारा पिलांकर भाषण कौशल विकास हो पार आम जापर भाषण कौशल से केते दूर होइछि। संप्रति पश्यामः भाषाया कार्यं वालाः भाषाया आवश्यकता किमर्थं भवति वयं तु भाषां पाठयामः किन्तु भाषाया आवश्यकता तेषां कृते कुत्र भवति इत्युक्ते ज्ञानप्राप्त्यर्थं ज्ञानप्राप्ति निमित्तं वयं भाषां पाठयामः। यत् अस्माकं संस्कृते यत् किमपि ज्ञानम् अस्ति तद्भवतु दार्शनिकक्षेत्र विषय ज्ञानं भवतु भौगोलिक ज्ञानं भवतु तदर्थमपि वयं भाषां पाठयामः। प्रश्नः भवति कदाचित् भाषां वयं किमर्थं पाठयामः इत्युक्ते ज्ञानप्राप्त्यर्थमपि अस्माकं भाषापाठनं भवति। यत्किमपि अस्ति शास्त्रं तस्य अध्ययनार्थं भाषा आवश्यकी अस्ति अतः वयं ज्ञानप्राप्त्यर्थं भाषां पाठयामः। विचाराणां विनिमयार्थमपि वयं भाषां पाठयामः। विचाराणाम् आदानप्रदानार्थमपि भाषायाः आवश्यकता भवति। यथा अहं यत् चिन्तयामि यदि अहं तत् प्रकाशनं करोमि कदाचित् पूर्वम् अहम् अनुभूतवान् जनाः संपूर्ण संस्कृतं न अवगच्छन्ति अतः इदानीम् अहम् उत्कलभाषा एव व्यवहारं करोमि अतः भाषा एव भवति उत्कलभाषा अपि अतः विचाराणाम् आदानप्रदानार्थमपि भाषा आवश्यकी भवति। सामाजिकजीवनस्य प्रगत्यार्थं सामाजिक जीवन इत्युक्ते भवन्तः इदानीं चिन्तयन्तु उत्कले निवसन्ति अतः उत्कलभाषा व्यवहारं कुर्वन्ति। सम्प्रति चिन्तयन्तु तमिल्नाडुं गतवन्तः तमिल्नाडु मध्ये इदानीं भवन्तः तेलुगुभाषा तत्र आवश्यकी भवति अथवा तमिळ्भाषा तत्र आवश्यकी भवति तस्यां भाषा विषये भवतः ज्ञानं नास्ति एव अतः भवतः विकासः तत्र तथा न भवति। तत्र जनाः यथा निवसन्ति तत्र भवतः निवासः तथा न भवति। भवन्तः स्वल्पाहारं कर्तुम् इच्छन्ति तत्र 100 रूप्यकाणि व्ययं कुर्वन्ति यद्यपि तत्रस्थे जनाः 20 रूप्यकाणि व्ययं कृत्वा भोजनं कुर्वन्ति। अतः सामाजिक मध्ये समाजे भवतः विकासार्थं सामाजिकजीवनस्य प्रगत्यार्थमपि भाषायाः आवश्यकता अस्ति। पुनश्च अस्ति व्यक्तित्वस्य निर्माणे उत्तम व्यक्तित्वस्य निर्माणार्थमपि भाषायाः आवश्यकं भवति। उत्तम व्यक्ति इदानीं चिन्तयन्तु यः यथा वदति यस्य भाषा यथा शुद्धिम् अस्ति स तथा समाजे एव स्वस्य परिचयं स्थापयति। प्रधानमन्त्री भवन्तः उदाहरणरूपेण नेतुम् अर्हन्ति तस्य भाषणशैली कथम् अस्ति येन तं सर्वे जनाः तस्मै स्निह्यन्ति एव। अग्रे अस्ति राष्ट्रीय एकता रक्षणार्थं राष्ट्र एकता इत्युक्ते एकस्य राष्ट्रस्य एकता रक्षणार्थमपि भाषायाः आवश्यकता अस्ति। तस्मिन् क्षेत्रे अपि भाषायाः आवश्यकता अधिकं भवति। यथा इदानीं वयं द्रष्टुं पारयामः अस्माकं देशे कीदृशी स्थितिः अस्ति। यतोहि मध्ये मध्ये एकस्य राज्यस्य जनाः अन्यराज्यजनैः साकमपि युद्धं कुर्वन्ति। पुनश्च देशे अपि अराजकता मध्ये मध्ये दृश्यते एव। तस्य कारणं किम् अस्ति? भाषा एव अस्ति। सम्पूर्णदेशस्य भाषा एका नास्ति एव अतः अपि जनानां मनसि कदाचित् समानरूपेण भावमपि न आगच्छति। राष्ट्रीय एकता रक्षणार्थमपि भाषायाः आवश्यकता भवति। चिन्तनशक्तेः वृद्ध्यार्थम् अस्माकं चिन्तनं कियत् सुदृढम् अस्ति चिन्तनशक्तिवृद्धिनिमित्तमपि भाषा आवश्यकी अस्ति एव। कलासंस्कृतेः रक्षणार्थं सम्प्रति वयं द्रष्टुं पारयामः अस्माकं उत्कलप्रदेशे
या संस्कृति पूर्वम् आसीत् समानसंस्कृतिः इदानीं नास्ति। जनान् इदानीम् ओडिसी नृत्यं न जानन्ति। पुनश्च इतोपि अस्माकम् ओडिया संस्कृतिमध्ये ये केऽपि पर्वः आसन् ते पर्वः तथा इदानीं जनाः न पालयन्ति। प्रथमाष्टमी भवतु इत्यादि पर्वः अपि जनाः न पालयन्ति, पर्वणः न पालयन्ति। कारणं किं? भाषायाः विलुप्ता भवति। यदि उत्कलप्रदेशे ओडिया भाषा विलुप्ता भवति चेत् सर्वे ओडिया पर्वणाम् अपि अत्र विलुप्ता भवति। अतः कला संस्कृतेः रक्षणार्थमपि भाषायाः आवश्यकं भवति। यदि एका भाषा सम्पूर्णरूपेण यदि एकस्मात् देशात् अथवा राज्यात् यदि नष्टं भवति तदुपरान्त् अपि तस्य संस्कृति कला अपि नष्टं भवति। यथा आङ्ग्लसर्वकाराणां यदा आगतवन्तः तस्मिन् काले ते भारते संस्कृतभाषायाः विलुप्तं कृतवन्तः। यस्मात् कारणात् भारतसंस्कृतेः नष्टं जातं, भारतीय सभ्यतायाः नष्टं जातम्। अतः भाषाविकासे भाषायाः विकासद्वारा कला संस्कृति अपि रक्षणं भवति। एते केचन लघु बिन्दवः सन्ति, अतः एतेषां विषये पुनश्च ओडियाभाषायाः व्याख्यानं न करोमि। अग्रे किञ्चित् पश्यामः। शिशवः भाषां कथं व्यवहरन्ति? एतत् तु सर्वेषां कृते आसीत् एव, किन्तु शिशवः कथं व्यवहरन्ति? शिशवः भाषाम् उपकरणरूपेण एव व्यवहरन्ति। यथा उपकरणं लघुशिशुः इदानीं किं करोति? भाषाम् उपकरणरूपेण कथं व्यवहरति इत्युक्ते प्रारम्भिकसमये सः किमपि वदति। इदानीं तस्य वार्तां यदि कश्चन न शृणोति चेत् सः किं करोति? क्रन्दति। अतः तस्य कृते क्रन्दनम् एकम् उपकरणम् अभवत्। तथैव स्वस्य भावम् अभिव्यक्तिनिमित्तं भाषा किं भवति? एकम् उपकरणम् एव भवति। शिक्षार्थं ज्ञानप्राप्तिनिमित्तमपि तेषां कृते भाषा आवश्यकी भवति। स्वस्य दक्षताविकासार्थमपि भाषा आवश्यकी भवति। सः कुत्रचित् भाषणं दातुं गच्छति अथवा क्रीडास्पर्धासु अपि गच्छति, तत्र सः यदि भाषां न जानाति तत्र समस्या भवति। चिन्तयन्तु, सः इदानीं राज्यस्तरीयक्रीडां क्रीडितुं गच्छति, किन्तु सः तत्रत्य भाषां न जानाति, अतः तस्य कृते समस्या भवति। अतः स्वस्य विकासार्थं भाषा नितान्ते आवश्यकी भवति। सामाजिकक्रियार्थं समाजे निवसति शिशुः, समाजे ये केऽपि क्रियाः भवन्ति तेषां क्रियार्थमपि, यथा भोजनालयं कथं गन्तव्यं, कुत्र किं करणीयम् इत्यादि विषये अपि ज्ञानार्थमपि भाषा आवश्यकी भवति। मानवसभ्यताः संस्कृतेः रक्षणार्थं, सभ्यता पुनश्च संस्कृतिरक्षणार्थमपि भाषा आवश्यकी भवति। स्वस्य बौद्धिकमानसिकविकासार्थमपि भाषा आवश्यकी भवति। सः तस्य चिन्तनशक्तिः अस्ति, सः प्रत्येकं बिन्दुं कथं सः चिन्तयति तदर्थमपि भाषा आवश्यकी भवति। तद् बौद्धिकं भवति। पुनश्च मानसिकस्तरे सः कियत् प्रस्तुतम् अस्ति, सः क्रोधितः भवति अथवा न भवति, एतेषां विषये अपि ज्ञानार्थमपि भाषा अत्यन्ता आवश्यकी भवति एव। अतः वदामः चेत् अस्माकं जीवने भाषायाः महत्त्वपूर्णम् अधिकं भवति। तत्र पुनश्च श्रवणस्य भाषणस्य महत्त्वम् इतोपि भवति। यदि सम्यक् रूपेण न शृणुमः, सम्यक् रूपेण यदि न वदामः, समाजे अस्माकं स्थितिः अत्यन्तः दुष्करः भवति एव। केवलम् अस्माकम् इति न, सर्वेषामेव स्थितिः समाना भवति। अतः अस्माकं जीवने भाषणस्य पुनश्च श्रवणस्य आवश्यकता नित्यान्तं भवति। अद्य अत्रैव समापयामः। सत्रं कथमासीत् भवन्तः कमेण्ट् बाक्स् मध्ये अपि वक्तुम् अर्हन्ति। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।